नमस्काराः बन्धवः। भवतां सर्वेषां श्रोतॄणां सिद्धान्तकौमुद्याः भ्वादिप्रकरणपाठे स्वागतम् अस्ति। विगते पाठे शुन्धशुद्धौ इति धातुपर्यन्तानां केषाञ्चित् धातूनां रूपाणि निगदितानि आसन्। ततः अग्रे अद्य अन्येषां धातूनां रूपाणि वक्तुं प्रक्रम्यते। अग्रे ग्रन्थः अस्ति अथ कवर्गीयान्ता अनुदात्तेतो द्विचत्वारिंशत्। अग्रे द्विचत्वारिंशत् धातवः सन्ति। द्व्यधिकाः चत्वारिंशत्। अग्रे ये धातवः सन्ति ते अनुदात्तेतः सन्ति। अनुदात्तेत्वात् आत्मनेपदिनः सन्ति। यथा पूर्वम् एधादीनां धातूनाम् आत्मनेपदे रूपाणि उक्तानि तथैव एतेषां कथ्यमानानां धातूनां रूपाणि ज्ञेयानि। ये धातवः अग्रे कथ्यन्ते ते कवर्गीयान्ताः सन्ति। कवर्गीयाः ये वर्णाः क ख ग घ ङ एते वर्णाः अन्तः अन्तावयवः येषां ते कवर्गीयान्ताः। ककारान्ताः खकारान्ताः गकारान्ताः घकारान्ताः ङकारान्ताश्च। यथा शीक्री सेचने अयं धातुः ककारान्तो वर्तते। शीक् ऋकारस्तु इदित् ऋकारस्तु इत् संज्ञको वर्तते, इदित् इति नहीं। शीक्री इत्यत्र ऋकारस्य इत् संज्ञा वर्तते। उपदेशे जनुनासिक इत् इति स च ऋकारः अनुदात्तः वर्तते। अतः अयं धातुः अनुदात्तेत अस्ति। अनुदात्तेत्वात् अनुदात्तङ्गित आत्मनेपदम् इति आत्मनेपदे अस्य रूपाणि भवन्ति। ऋकारः किमर्थम् इत् कृतः इति विषये पूर्वमेव उक्तम् अस्ति। ऋकारस्य इत् संज्ञा विधानस्य किं फलम् अस्ति इति पूर्वम् उक्तम् अस्ति। किं फलम् उक्तम् अस्ति स्मर्यते? नागलोपि शाश्वृदिताम् इति सूत्रेण चङ्परेणौ यः उपधा ह्रस्वः प्राप्यते णौ चङ् उपधाया ह्रस्वः इति सूत्रेण तस्य ह्रस्वविधानस्य निषेधो भवति। केन भवति निषेधः? नागलोपि शाश्वृदिताम् इति सूत्रेण। तदर्थम् अर्थात् चङ्परे णौ परतः प्राप्तस्य ह्रस्वस्य उपधा ह्रस्वस्य निषेधाय विद्यते किं ऋदित्करणम्। शीक् धातोः रूपाणि आत्मनेपदिनां धातूनां रूपाणि यथा पूर्वम् उक्तानि एधादीनां तथैव भवन्ति। अन्ये विस्मृतिं यातानि न स्युः तानि रूपाणि। यथा एद धातोः एदते एदेते एधन्ते तथैव प्रक्रियायां कश्चन विशेषो नास्ति। प्रक्रिया सर्वा या पूर्वम् उक्ता सैव वर्तते। शीक् धातुः अस्ति वर्तमाने लट्। लटः स्थाने प्रथम पुरुषैकवचने आत्मनेपदे तादेशः कर्तरि शप्। शीक् त प्रत्ययस्य टेः अकारस्य इत आत्मनेपदानां टेरे इति हेत्वं शीकते। लटि रूपाणि सन्ति शीकते शीकेते शीकन्ते शीकसे शीकेते
शीकद्वे शीके शीकावहे शीकामहे। लिटि शीक धातो परोक्षे लिटि लिटि लिट स्थाने प्रथम पुरुष एक वचने तादेशे तस्य स्थाने लिटस्तजयो ऋषिरेचि इति एषादेशे षकारस्य इत संज्ञायां शीक ए इत्यत्र धातोर द्वित्वे पूर्वस्य अभ्यास संज्ञायाम अभ्यासे हलादिशेषे शीक ए इत्यत्र अभ्यासे इकारस्य दीर्घस्य ह्रस्वः इति सूत्रेण ह्रस्वो विधीयते। शीर्षिक ए सम्मेलने शीर्षिके एवं शीर्षिक इत्यत्र प्रत्ययोगे सर्वाणि रूपाणि सिद्ध्यन्ति। शिशिके शिशिकाते शिशिकिरे शिशिकिषे शिशिकाथे शिशिकिद्वे शिशिके शिशिकिवहे शिशिकिमहे। असह्यः से आदेशः तस्य वहेश्च महेश्च बलाद्यार्धातुकत्वात् विरागमो भवति। लुटि शीकिता शीकितारौ शीकितारः शीकिताशे शीकिताशाते शीकिताद्वे शीकिताहे शीकितास्महे शीकितास्महे। लृटि शीकिष्यते शीकिष्येते शीकिष्यन्ते शीकिष्यसे शीकिष्येते शीकिष्यद्वे शीकिष्ये शीकिष्यावहे शीकिष्यामहे। लोटि शीकतां शीकेतां शीकन्तां शीकस्व शीकेतां शीकध्वं शीकै शीकावहै शीकामहै। लङि अशीकत अशीकेतां अशीकन्त अशीकथाः अशीकेतां अशीकध्वं अशीके अशीकावहि अशीकामहि। विधिलिङि शीकेत शीकेयातां शीकेरन् शीकेथाः शीकेयातां शीकेध्वं शीकेय शीकेवहि शीकेमहि। आशीर्लिङि शीकिशीष्ट शीकिशीयास्तां शीकिशीरन् शीकिशीष्ठाः शीकिशीयास्तां शीकिशीध्वं शीकिशीय शीकिशीवहि शीकिशीमहि। लुङि अशीकिष्ट अशीकिशातां अशीकिशत अशीकिष्ठाः अशीकिशातां अशीकिध्वं अशीकिध्वं मतभेदेन रूपद्वयं भवति। अशीकिषि अशीकिष्वहि अशीकिष्महि। लृङि अशीकिष्यत अशीकिष्येताम् अशीकिष्यन्त अशीकिष्यथाः अशीकिष्येताम् अशीकिष्यध्वम् अशीकिष्ये अशीकिष्यावहि अशीकिष्यामहि। तालव्यादिः अस्य धातोः आदिः षकारः तालव्यः वर्तते। दन्त्यादिः इत्येके एके अन्ये केचन आचार्याः वदन्ति यत् अयं धातुः दन्त्य सकारादिः वर्तते। तेषां मते सीकते सिसेके सीकिता सीकिष्यते इत्यादीनि रूपाणि भवन्ति। तालव्य षकारस्य स्थाने दन्त्य सकारः अयमेव भेदः। अग्रे लोक्रि दर्शने लोक्रि धातुः दर्शने अर्थे वर्तते। अयमपि ऋदित् वर्तते। फलं तु तदेव। इकारस्य संज्ञायाः फलं लौचन्युक्तायाः ह्रस्वः इति सूत्रेण प्राप्तस्य उपधा ह्रस्वस्य निषेधः नागलोपिशाश् प्रवृत्ताम् इति सूत्रेण। दर्शने अर्थे अस्य धातोः प्रयोगः बाहुल्येन भवति। लोकते अवलोकते आलोकते विलोकते अवलोक्य विलोक्य आलोक्य अर्थात दृष्ट्वा भवतु। तर्हि अस्य रूपाणि वक्तव्यानि लटि लोकते लोकेते लोकन्ते लोकसे लोकेते लोकद्वे लोके लोकावहे लोकामहे। लिटि लुलोके अभ्यासे ओकारस्य ह्रस्वः उकारो भवति। एच इक् ह्रस्वादेशे ह्रस्वादेशे कर्तव्ये एचः स्थाने
इक् आदेशो भवति। अभ्यासेयः ओकारः तस्य ह्रस्वादेशो विधातव्यः ह्रस्वः इति सूत्रेण। तर्हि ओकारस्य ह्रस्वः कः भवति? ओकारस्तु ह्रस्वो नास्ति। ए ओ ऐ औ एते वर्णाः ह्रस्वाः न सन्ति, दीर्घाः सन्ति, प्लुताः सन्ति। एचामपि 12 तेषां ह्रस्वाभावात्। तर्हि ओकारः यदा ह्रस्वो नास्ति तर्हि तस्य स्थाने ह्रस्वादेशे कर्तव्ये कः आदेशो भविष्यति इत्याशंकायां भगवता सूत्रितं किम् एच इक् ह्रस्वादेशे। ह्रस्वादेशे कर्तव्ये एचः स्थाने इक् आदेशो भवति। तेन एकारस्य स्थाने अन्तर्तम्यात् इकारः, ओकारस्य स्थाने उकारः, ऐकारस्य स्थाने इकारः, औकारस्य स्थानेपि उकारः। अभ्यासे ओकारस्य ह्रस्वे उकारे कृते रूपं भवति लुलोके। लुलोके लुलोकाते लुलोकिरे लुलोकिषे लुलोकाते लुलोकिद्वे लुलोके लुलोकिवहे लुलोकिमहे। लुटि लोकिता लोकितारौ लोकितारः लोकितासे लोकितासाते लोकिताद्वे लोकिताहे लोकितास्वहे लोकितास्महे। लृटि लोकिष्यते लोकिष्येते लोकिष्यन्ते लोकिष्यसे लोकिष्येते लोकिष्यद्वे लोकिष्ये लोकिष्यावहे लोकिष्यामहे। लोटि लोकतां लोकेतां लोकन्तां लोकस्व लोकेतां लोकत्वं लोकै लोकावहै लोकामहै। लङि अलोकत अलोकेतां अलोकन्त अलोकथाः अलोकेतां अलोकत्वं अलोके अलोकावहि अलोकामहि। विधिलिङि लोकेत लोकेयातां लोकेरन् लोकेथाः लोकेयातां लोकेत्वं लोकेय लोकेवहि लोकेमहि। आशीर्लिङि लोकिशिष्ट लोकिशीयास्तां लोकिशीरन् लोकिशिष्ठा लोकिशीयास्तां लोकिशीत्वं लोकिशीय लोकिशीवहि लोकिशीमहि। लुङि अलोकिष्ट अलोकिशातां अलोकिशत अलोकिष्ठाः अलोकिशातां अलोकिड्वम् अलोकिध्वम् अलोकिषि अलोकिष्वहि अलोकिष्महि। लृङि अलोकिष्यत अलोकिष्येताम् अलोकिष्यन्त अलोकिष्यथाः अलोकिष्येताम् अलोकिष्यत्वम् अलोकिष्ये अलोकिष्यावहि अलोकिष्यामहि। एवं च लुक् धातोः रूपाणि जातानि। साहित्ये लोकव्यवहारे च अस्य धातोः प्रयोगः प्राचुर्येण भवति। अग्रे वर्तते श्लोक्रि संघाते। संघाते संघातः अत्र कः उच्यते? संघातो ग्रन्थः ग्रन्थः ग्रन्थनं गुम्फनं ग्रन्थादीनां पुस्तकादीनां यत् ग्रन्थनं तस्मिन् अर्थे अत्र संघात शब्दो वर्तते। स च इह ग्रथ्यमानस्य ग्रन्थितुर्वा व्यापारः। ग्रन्थनं यद् वस्तु ग्रथ्यते पुस्तकादि तस्यापि व्यापारः अर्थात् ग्रन्थि भवनम्। यश्च ग्रन्थते ग्रन्थिता यः कर्ता पुरुषः तस्यापि व्यापारः अर्थात् ग्रन्थकरणम्। ग्रन्थि भवने ग्रन्थीकरणे च उभयोरपि अर्थयोः अयं धातुः वर्तते। तेन यदि ग्रथ्यमानस्य पुस्तकादेः व्यापारः ग्रन्थि भवनं तदा अयं धातुः अकर्मको भवति। यदि च ग्रन्थितुः व्यापारः ग्रन्थकरणं तदा सकर्मको भवति।
तदेव उक्तम स च इह ग्रथ्यमानस्य व्यापारो ग्रंथितुर्वा आद्य अकर्मकः। ग्रथ्यमानस्य व्यापारे अयं धातुः अकर्मकः अस्ति। ग्रंथितुः व्यापारे अयं धातुः। ग्रथ्यमानस्य पुस्तकादेर व्यापारे अयं धातुः अकर्मकः। ग्रंथितुः देवदत्तादेः ग्रंथन व्यापारे अयं धातुः सकर्मकः। तदेव लिखितम् अस्ति आद्य अकर्मको द्वितीय सकर्मकः। रूपाणि लटि श्लोकते श्लोकेते श्लोकन्ते श्लोकसे श्लोकेते श्लोकत्वे श्लोके श्लोकावहे श्लोकामहे। लिटि शुश्लोके शुश्लोकाते शुश्लोकिरे शुश्लोकिषे शुश्लोकाते शुश्लोकिद्वे शुश्लोके शुश्लोकिवहे शुश्लोकिमहे। लुटि श्लोकिता श्लोकितारौ श्लोकितारः श्लोकितासे श्लोकितासाते श्लोकिताद्वे श्लोकिताहे श्लोकितास्महे श्लोकितास्महे। लिटि श्लोकिष्यते श्लोकिष्यते श्लोकिष्यन्ते श्लोकिष्यसे श्लोकिष्यते श्लोकिष्यद्वे श्लोकिष्ये श्लोकिष्यावहे श्लोकिष्यामहे। लोटि श्लोकतां श्लोकेतां श्लोकन्तां श्लोकस्व श्लोकेतां श्लोकध्वं श्लोकै श्लोकावहै श्लोकामहै। लङि अश्लोकत अश्लोकेतां अश्लोकन्त अश्लोकथाः अश्लोकेतां अश्लोकध्वं अश्लोके अश्लोकावहि अश्लोकामहि। विधिलिङि श्लोकेत श्लोकेयातां श्लोकेरन् श्लोकेथाः श्लोकेयातां श्लोकेध्वं श्लोकेय श्लोकेवहि श्लोकेमहि। आशीर्लिङि श्लोकिशिष्ट श्लोकिशीयास्तां श्लोकिशीरन् श्लोकिशिष्ठाः श्लोकिशीयास्तां श्लोकिशीध्वं श्लोकिशीय श्लोकिशीवहि श्लोकिशीमहि। आशीर लिंगी जाता नहीं रूपाणी। लुंगी अश्लोकिष्ट अश्लोकिशातां अश्लोकिशत अश्लोकिष्ठाः अश्लोकिशातां अश्लोकिध्वं अश्लोकिध्वं अश्लोकिषि अश्लोकिष्वहि अश्लोकिष्महि। लृङि अश्लोकिष्यत अश्लोकिष्येतां अश्लोकिष्यन्त अश्लोकिष्यथाः अश्लोकिष्येतां अश्लोकिष्यध्वं अश्लोकिष्ये अश्लोकिष्यावहि अश्लोकिष्यामहि। अग्रे द्रेक्री ध्रेक्री शब्दोत्साहयोः। एतौ धातु शब्दे अर्थे उत्साहे अर्थे च वर्तेते। शब्दः शब्दनं शब्दकरणं उत्साहः कः अत्र उच्यते उत्साहो वृद्धिरौद्धत्यं च। वृद्धिः अपि उत्साह शब्दस्य अर्थः औद्धत्यम् उद्धतता उद्धति भावः सोऽपि उत्साह शब्दस्य अर्थः। एतेषु अर्थेषु इमौ धातु वर्तेते। रूपाणि द्रेक्री धातोः द्रेकते द्रेकेते द्रेकन्ते द्रेकसे द्रेकेथे द्रेकद्वे द्रेके द्रेकावहे द्रेकामहे। लिटि दिद्रेके दिद्रेकाते दिद्रेकिरे दिद्रेकिषे दिद्रेकाते दिद्रेकिद्वे दिद्रेके दिद्रेकिवहे दिद्रेकिमहे। लुटि द्रेकिता द्रेकितारौ द्रेकितारः द्रेकिताशे द्रेकिताशाते द्रेकिताद्वे द्रेकिताहे द्रेकितास्महे द्रेकितास्महे। लिटि द्रेकिष्यते द्रेकिष्यते द्रेकिष्यन्ते द्रेकिष्यसे द्रेकिष्यते द्रेकिष्यद्वे द्रेकिष्ये द्रेकिष्यावहे द्रेकिष्यामहे। लोटि द्रेकतां द्रेकेतां द्रेकन्तां द्रेकस्व द्रेकेतां द्रेकध्वं द्रेकै द्रेकावहै द्रेकामहै। लङि अद्रेकत अद्रेकेताम् अद्रेकन्त अद्रेकथाः अद्रेकेताम् अद्रेकध्वं अद्रेके अद्रेकावहि अद्रेकामहि। विधिलिङि द्रेकेत द्रेकेयातां द्रेकेरन् द्रेकेथाः द्रेकेयातां द्रेकेध्वं द्रेकेय द्रेकेवहि द्रेकेमहि। आशीर्लिङि द्रेकिशिष्ट द्रेकिशीयास्तां द्रेकिशीरन् द्रेकिशिष्ठाः द्रेकिशीयास्तां द्रेकिशीध्वं द्रेकिशीय द्रेकिशीवहि द्रेकिशीमहि।
लुङि अद्रेकिष्ट अद्रेकिशाताम अद्रेकिशत अद्रेकिष्ठा अद्रेकिशाताम अद्रेकिड्वम अद्रेकिध्वम अद्रेकिशी अद्रेकिष्वहि अद्रेकिष्मयि लृङि अद्रेकिष्यत अद्रेकिष्यताम अद्रेकिष्यन्त अद्रेकिष्यथा अद्रेकिष्यताम अद्रेकिष्यध्वम अद्रेकिष्ये अद्रेकिष्यावहि अद्रेकिष्यामहि एवमेव द्रेक धातोः अपि द्रेक धातोः रूपाणि दकारः वर्तते आदौ अस्य धकारः लटि द्रेकते लिटि दिद्रेके लुटि द्रेकिता लिटि द्रेकिष्यते लोटि द्रेकताम लङि अद्रेकत विधिलिङि द्रेकेत आशीर्लिङि द्रेकिशिष्ट लुङि अद्रेकिष्ट लृङि अद्रेकिष्यत अग्रे वर्तते रेक्री शंकायाम शंकायाम आशंकायाम रेक्री धातु वर्तते अग्रे शक्ति धातुरपि आगच्छति शंकायाम शक्ति धातुः अपि शंकायां वर्तते तथैव रेक्री धातुः अपि शंकायां वर्तते रेक धातोः रूपाणि लटि रेकते रेकेते रेकन्ते रेकसे रेकेते रेकद्वे रेके रेकावहे रेकामहे लिटि रिरेके रिरेकाते रिरेकिरे रिरेकिषे रिरेकाते रिरेकिद्वे रिरेके रिरेकिवहे रिरेकिमहे लुटि रेकिता रेकितारौ रेकितारः रेकितासे रेकिताशाते रेकिताद्वे रेकिताये रेकितास्महे रेकितास्महे लृटि रेकिष्यते रेकिष्यते रेकिष्यन्ते रेकिष्यसे रेकिष्येते रेकिष्यद्वे रेकिष्ये रेकिष्यावहे रेकिष्यामहे लोटि रेकताम रेकेताम रेकन्ताम रेकस्व रेकेताम रेकध्वम रेकै रेकावहै रेकामहि लङि अरेकत अरेकेताम अरेकन्त अरेकथा अरेकेताम अरेकध्वम अरेके अरेकावहि अरेकामहि विधिलिङि रेकेत रेकेयाताम रेकेरन् रेकेता रेकेयाताम रेकेध्वम रेकेय रेकेवहि रेकेमहि आशीर्लिङि रेकिशिष्ट रेकिशीयास्ताम रेकिशीरन् रेकिशिष्ठा रेकिशीयास्ताम रेकिशीध्वम रेकिशीय रेकिशीवहि रेकिशीमहि लुङि अरेकिष्ट अरेकिशाताम अरेकिशत अरेकिष्ठा अरेकिशाताम अरेकिड्वम अरेकिध्वम अरेकिशी अरेकिष्वहि अरेकिष्महि लृङि अरेकिष्यत अरेकिष्यताम अरेकिष्यन्त अरेकिष्यथा अरेकिष्यताम अरेकिष्यध्वम अरेकिष्ये अरेकिष्यावहि अरेकिष्यामहि अग्रे सेक्री श्रेक्री स्रकी श्रकी श्लकी एते पंचधातवः सन्ति गतौ अर्थे तत्र आद्याः त्रयः नहीं आद्यौ द्वौ द्वौ एव ऋजितौ वर्तेते अन्त्यास्त्रयः इदितः सन्ति तेषाम् इदित्वात् नुमागमो भवति प्रतिलकारम् एकैकं रूपम् उच्यते अभ्यासस्तु संजातः एव सेक्री धातोः लटि सेकते लिटि सिसेके लुटि सेकिता लिटि सेकिष्यते लोटि सेकताम लङि असेकत विधिलिङि सेकेत आशीर्लिङि सेकिशिष्ट लुङि असेकिष्ट लिङि असेकिष्यत तथैव श्रेक्री अत्र मध्ये रेफः विशेषः अस्ति श्रेकते लटि लिटि सिश्रेके लुटि श्रेकिता लिटि श्रेकिष्यते लोटि श्रेकताम लङि अश्रेकत विधिलिङि श्रेकेत आशीर्लिङि श्रेकिशिष्ट लुङि अश्रेकिष्ट लृङि अश्रेकिष्यत अग्रे स्रकी धातु वर्तते अयम् इदित् इदित्वात् नुम् नुमागमस्य नकारस्य अनुस्वारः अनुस्वारस्य परसवर्णः नकारो भवति रूपं भवति लटि स्रङ्कते लिटि सस्रङ्के
लुटि स्रंकिता लिटि स्रंकिष्यते लोटि स्रंकताम लंगि अस्रंकत विधिलिंगि स्रंकेत आशीर्लिंगि स्रंकिशिष्ट लुंगि अस्रंकिष्ट लिंगि अस्रंकिष्यत। अग्रे श्रकी वर्तते तत्र पूर्व धातोः सकारः दन्त्यः आसीत् अस्य शकारः तालव्यः अस्ति। रूपाणि तथैव लटि श्रंकते लिटि शश्रंके लुटि श्रंकिता लिटि श्रंकिष्यते लोटि श्रंकताम लंगि अश्रंकत विधिलिंगि श्रंकेत आशीर्लिंगि श्रंकिशिष्ट लुंगि अश्रंकिष्ट लिंगि अश्रंकिष्यत। श्लकी धातोः लटि श्लंकते लिटि शश्लंके लुटि श्लंकिता लिटि श्लंकिष्यते लोटि श्लंकताम लंगि अश्लंकत विधिलिंगि श्लंकेत आशीर्लिंगि श्लंकिशिष्ट लुंगि अश्लंकिष्ट लिंगि अश्लंकिष्यत। तदेव उक्तं त्रयो दन्त्यादयः आद्याः त्रयः सेक्री श्रेक्री स्रकी एतेषां त्रयाणां धातूनाम् आदिः वर्णः दन्त्यः सकारः अस्ति। द्वौ तालव्यादि अन्त्यौ द्वौ श्रकी श्लकी एतयोः आदिः षकारः तालव्यः वर्तते। अशोपदेशत्वात् न शः सेक धातुः शोपदेशो नास्ति यद्यपि शोपदेश लक्षणम् अत्र घटते। शोपदेश लक्षणम् अस्ति दन्त्याजन्त शादयः शोपदेशाः स्युः। शेक धातुः अच परक सकारादि वर्तते। दन्त्याजन्त शादयः इत्यस्य अर्थः दन्त परक सकारादि अथवा अच परक सकारादि। शेक इति अच परक सकारादि अस्ति तथापि अयं धातुः शोपदेशो नास्ति यतोहि शोपदेश लक्षणे सप्त धातूनां पर्युदाशो वर्तते। शेक सृप सृज स्त्री श्री स्त्री सृज स्त्री स्त्यान्ये दन्त्याजन्त शादयः एकाचः शोपदेशाः स्युः श्वश्क श्विद श्वद श्वञ्ज स्वप स्मिनः। शेक धातुः पर्युदस्तो वर्तते अतः अयं शोपदेशो नास्ति। तस्मात् कारणात् अस्य सकारः यः आदिः सकारः स आदेश रूपो नास्ति। अतः इणः परत्वे अपि तस्य सकारस्य आदेश प्रत्ययो इत्यनेन षत्वं मूर्धन्यादेशो न भवति। कुत्र लिटि लकारे सिसेके इत्यत्र। अभ्यासे इण वर्तते इकारः तस्मात् परः सकारः अस्ति परन्तु सः आदेश रूपो नास्ति। यदि धातुः शोपदेशः स्यात् तर्हि शकारस्य धात्वादेः शः सः इत्यनेन दन्त्य सकारादेशे आदेश रूपः स्यात् तदा षत्वापत्तिः स्यात् भवति। अत्रैव पाठविरामो विधेयः। ओम शान्तिः शान्तिः शान्तिः।